पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्। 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 पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्।
पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां। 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 पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां।
पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् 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 पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्
पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां। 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 पत्नीं मनोरमां देहि मनोवृतानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां।